ओम नमो भगवते वासुदेवाय कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं मे। श्रीमद्भागवत महापुराणं प्रथमस्कन्ध अथ द्वितीयोत्सवः। व्यासवाच इति सम्प्रश्नसंवृष्णो विप्राणां ब्रह्मर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव पुत्रेति तन्मयतया तरवो विनेदुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि यः स्वानुभावमखिलश्रुतिसारमेक मध्यात्मदीपमतितिरेति शतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधु पृष्ठोऽहं भवद्भिर्लोकमङ्गलं यत्कृतः कृष्णसम्प्रश्नो येनात्मा सुप्रसीदति स वै पुंसां परो धर्मो यतो भक्तिरदोक्षजे अहेतुक्या प्रतिहता ययात्मा सम्प्रसीदति। वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्यासु वैराग्यं ज्ञानं च यदहेतुकं धर्मः सुनिष्ठितः पुंसां विश्वक्षेण कथासु यः नोत्पादयद्यतिरतिं श्रमैव हि केवलं धर्मस्य ह्यापवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः कामस्य नेन्द्रियप्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यस्येह कर्मभिः वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते तत्सद्दधानमुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि च आत्मानं भक्त्या श्रुतगृहीतया अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागसः सनुष्ठितस्य धर्मस्य संसिद्धिर्हर्तोषणम् तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यतः यदनुध्यासिना युक्ताः कर्मग्रन्थि निबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिं शुश्रूषोः श्रद्दधानस्य वासुदेव कथारुचिः स्यान्महत् सेवया विप्राः पुण्यतीर्थनिषेवणात् शृण्वतां सुखतां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तःस्थो ह्यभद्राणि विदनोति सुहृत्सतां नष्टप्रायस्व भद्रेषु नित्यं भागवत सेवया भगवत्युत्तमश्लोके भक्तिर्भवति नैष्ठिके तदा रजस्तमो भावाः कामलोभादयश्च चेत एतैरनाविद्धमे स्थितं सत्त्वे प्रसीदति एवं प्रसन्नमनसो भगवत् भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते भिद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवते कुर्वन्त्यात्मा प्रसादने मे सत्त्वं रजस्तमैतिरे प्रकृतिर्गुणास्तैर्युक्तः परः पुरुष एक इहास्य धत्ते स्थित्यादे हरिविरिञ्चि हरेति संज्ञाः श्रेयांसि तत्र खलु सत्ततनोर्नृणां स्युः पार्थिवाद्दारुणो धूमस्तमादग्निस्त्रयीमयः तमसस्तो रजस्तस्मात् सत्त्वं यद् ब्रह्मदर्शनमे भेजिरे मुनयोथाग्रे भगवन्त मदोक्षजमे सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनुतानिह मुमुक्षवो घोररूपान् हित्वा भूतपतिनथ नारायणकलाः शान्ता भजन्ति ह्यनसूयवः रजस्तमः प्रकृतयः समशीला भजन्ति वै पितृभूत प्रजेशादीन् श्रियैश्वर्यप्रजेप्सवः वासुदेव परा वेद वासुदेव परामखाः वासुदेव परा योग वासुदेव पराः क्रियाः वासुदेव परं ज्ञानं वासुदेव परं तपः वासुदेव परो धर्मो वासुदेव परा गतिः स एवेदं ससर्जाग्रे भगवानात्ममायया सदसद्रूपया चासो गुणमय्या गुणो विभुः
तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्ट आभाति विज्ञानेन विजृम्भितः यथा यवहितो बह्निर्दारुस्वेकः स्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान् असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियात्मभिः स्वर्निमित्तेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान् भावयत्ते स सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतो देवतिर्यङ्नरादिषु। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने द्वितीयोत्सवः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। राधे राधे।